ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच एवं भगवतादिष्टो दुर्वासाश्चक्रतापितः अम्बरीषमुपावृत्य तत्पादौ दुःखितो ग्रहीत्। तस्य सोऽद्यमनं वीक्ष्य पादस्पर्शविलज्जितः अस्तावीत्तद्धरेरस्त्रं कृपया पीडितो भृशम्। अम्बरीष उवाच त्वमग्निर्भगवान् सूर्यस्त्वं सोमो ज्योतिषां पतिः त्वमापस्त्वं क्षितिर्व्योमवायुर्मात्रेन्द्रियाणि च सुदर्शन नमस्तुभ्यं सहस्राराच्युतप्रिया सर्वास्त्रघातिन् विप्राय स्वस्ति भूया इडस्पते। त्वं धर्मस्त्वमृतं सत्यं त्वं यज्ञोऽखिलयज्ञभुक् त्वं लोकपालः सर्वात्मा त्वं तेजः पौरुषं परम्। नमः सुनाभाखिलधर्मसेतवे ह्यधर्मशीलासुरधूमकेतवे त्रैलोक्यगोपाय विशुद्धवर्चसे मनोजवायाद्भुतकर्मणे गृणे। त्वत्तेजसा धर्ममयेन संहृतं तमः प्रकाशश्च धृतो महात्मनाम्। दुरत्यजस्ते महिमा गिरां पते त्वद्रूपमेतत्सदसत्परावरम्। यदा विसृष्टस्त्वमनञ्जनेन वै बलं प्रविष्टो जितदैत्यदानवम्। बाहूदरोर्वङ्घ्रिशिरोधराणि वृक्नन्नजस्रं प्रधने विराजसे। सत्त्वं जगत्त्राणखलप्रहाणये निरूपितः सर्वसहो गदाभृता। विप्रस्य चास्मत्कुलदैवहेतवे विधेहि भद्रं तदनुग्रहो हि नः। यद्यस्ति दत्तमिष्टं वा स्वधर्मो वा स्वनुष्ठितः कुलन्नो विप्रदैवं चेद्विजो भवतु विज्वरः। यदि नो भगवान् प्रीत एकः सर्वगुणाश्रयः सर्वभूतात्मभावेन द्विजो भवतु विज्वरः। श्रीशुक उवाच इति संस्तुवतो राज्ञो विष्णुचक्रं सुदर्शनम् अशाम्यत्सर्वतो विप्रं प्रदहद्राजयाज्ञया। स मुक्तोऽस्त्राग्नितापेन दुर्वासा स्वस्तिमांस्ततः प्रशशंस तमुर्वीशं युञ्जानः परमाशिषः। दुर्वासा उवाच अहो अनन्तदासानां महत्त्वं दृष्टमद्य मे। कृतागसोऽपि यद्राजन्मङ्गलानि समीहसे। दुष्करः को नु साधूनां दुस्त्यजो वा महात्मनां। यैः सङ्गृहीतो भगवान् सात्वतां वृषभो हरिः। यन्नामश्रुतिमात्रेण पुमान् भवति निर्मलः। तस्य तीर्थपदः किं वा दासानामवशिष्यते। राजन्ननुगृहीतोऽहं त्वयाति करुणात्मना। मदघं पृष्ठतः कृत्वा प्राणाजन्मेऽभिरक्षिताः। राजा तमकृताहारः प्रत्यागमनकाङ्क्षया चरणावुपसङ्गृह्य प्रसाद्य समभोजयत्। सोषित्वा धृतमानीतमातिथ्यं सार्वकामिकम्। तृप्तात्मा नृपतिं प्राह भुज्यतामिति सादरम्। प्रीतोऽस्म्यनुगृहीतोऽस्मि तव भागवतस्य वै। दर्शनस्पर्शनालापैरातिथ्येनात्ममेधसा। कर्मावदातमेतत्ते गायन्ति स्वस्त्रियो मुहुः। कीर्तिं परमपुण्याञ्च कीर्तयिष्यति भूरियम्। श्रीशुक उवाच एवं संकीर्त्य राजानं दुर्वासाः परितोषितः। ययौ विहाय सामन्त्य ब्रह्मलोकमहैतुकम्। संवत्सरोऽत्यगात्तावद्यावता नागतो गतः। मुनिस्तद्दर्शनाकाङ्क्षो राजा भक्षो बभूवः।
गते च दुर्वाससि सोऽम्बरीशो द्विजोपयोगातिपवित्रमाहरत् ऋषेर्विमोक्षं व्यसनं च बुद्ध्वा मेने स्ववीर्यं च परानुभावम् एवं विधानेकगुणः स राजा परात्मनि ब्रह्मणि वासुदेवे क्रियाकलापैः समुवाह भक्तिं यया विरिञ्च्यान्निरयांश्चकार अथाम्बरीशस्तनयेषु राज्यं समानशीलेषु विसृज्य धीरः वनं विवेशात्मनि वासुदेवे मनोदधध्वस्तगुणप्रवाहः इत्येतत्पुण्यमाख्यानमम्बरीशस्य भूपतेः सङ्कीर्तयन्ननुध्यायन् भक्तो भगवतो भवेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धेऽम्बरीशचरितं नाम पञ्चमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।